प्रियाः छात्राः संस्कृत EPG पाठशालायाम् अत्र भवतां समेषां स्वागतं करोमि। अद्य नाट्यशास्त्रस्य प्रथमाध्यायस्य ये प्रारम्भिकाः 40 श्लोकाः सन्ति, तेषु श्लोकेषु यह विषयः प्रतिपादितः स एव विषयः अस्मिन् पाठ्यांशे प्रस्तोष्यते। भवन्तः सर्वे जानन्ति यत् अस्मदीया आर्षपरम्पराया वेदं महन्महत्त्वं ददाति। वेदोऽखिलो धर्ममूलं वेदात् सर्वं प्रसिद्ध्यति इति सूक्तानि लोके विद्वन्मण्डले च प्रथितानि सन्ति। अनेन सिद्ध्यति यत् ज्ञानं विज्ञानं सर्वं वेदात् एव प्रसिद्ध्यति। इतिहासपुराणादीनि अपि वेदार्थम् उपबृंहयितुम् एव निर्मितानि। तेषु यत्किञ्चित् प्रतिपादितं तत् साररूपेण गृहीत्वा आचार्यभरतः नाट्यशास्त्रं प्रणीतवान्। सुरासुरैः प्रार्थितः ब्रह्मा प्रथमं नाट्यवेदं चकार। ततश्च तस्य प्रयोगार्थं स सुरान् आज्ञापयामास, किन्तु ये देवाः ते स्वकीयम् असामर्थ्यं प्रकटयामासुः। ततः ब्रह्मा आचार्यभरतम् आदिदेश। आचार्यभरतः स्वकीयैः पुत्रैः सह तस्य नाट्यवेदस्य प्रथमतया संक्षेपं कृतवान्। तत् संक्षिप्तेन नाट्यशास्त्रेण यत् प्रयोगः अभूत्, तस्मिन् प्रयोगे तस्य पुत्राणामपि महान् सहयोग आसीत्। नाट्यशास्त्रस्य प्रथमे अध्याये प्रारम्भिके 40 श्लोकसमूहे मुनीनां भरतं प्रति प्रश्नाः सन्ति। ततः तेषां प्रश्नानां समाधानरूपं यद् वस्तु प्रकटितं तत् भरतमुनिः तान् आख्यापयत्। ततश्च ये प्रयोगाः आसन् तान् प्रयोगान् प्रस्तुत्य अन्तिमे अंशे भरतपुत्राणां नामानि परिगणितानि सन्ति। शतमिताः भरतपुत्राः इति नाट्यशास्त्रं वेदयति। एतदेव अस्माभिः अद्य पठनीयम्। अस्मिन् पाठ्यांशे प्रथमतः मङ्गलाचरणं विमृष्टं। कस्यचिदपि कार्यस्य प्रारम्भे मङ्गलाचरणं कर्तव्यम् इति शिष्टाचारः। कार्यस्य ग्रन्थस्य वा निर्विघ्नं समाप्तये मङ्गलाचरणं क्रियते। अत्र नाट्यशास्त्रस्यापि प्रारम्भे तत्कर्ता भरतमुनिः मङ्गलाचरणं विधत्ते। प्रणम्य शिरसा देवौ पितामहमहेश्वरौ नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणा यदुदाहृतं। मङ्गलाचरणं त्रिविधम् इष्यते। आशीर्नमस्क्रिया वस्तुनिर्देशो वापि तन्मुखम्। एवं हि मङ्गलाचरणम् आशीर्वादात्मकं नमस्कारात्मकं वस्तुनिर्देशात्मकं च भवति। अत्र अस्मिन् मङ्गलाचरणे अस्य त्रयो भेदाः सम्भवन्ति। श्लोकस्य प्रथमपङ्क्तौ नमस्कारात्मकं, द्वितीयपङ्क्तौ वस्तुनिर्देशात्मकं मङ्गलम् अनुष्ठितं। नाट्यशास्त्रं प्रवक्ष्यामि इति भरतमुनेः प्रतिज्ञावचनम्। अनेन ऋषिभ्यः शिष्येभ्यो लोकाय च भरतमुनिः नाट्यशास्त्रस्य सनिदर्शनं ज्ञानं दास्यति यद् ब्रह्मा तस्मै मुनये दत्तवान् इति प्रतिज्ञायते। गुरवो यत् किमपि कस्मैश्चित् ददति
तत्प्रसादावस्थायाम् एव अतस्तद्दानं प्रसादरूपम् अथ चाशीर्वादरूपम् एव भवति। एवं ह्यत्र नाट्यशास्त्रं प्रवक्ष्यामि इत्यनेन आशीर्वादात्मकं मङ्गलाचरणं ध्वन्यते। आशीर्वादप्रदाने नाट्यशास्त्रप्रवचने विघ्नो मा आयातु इति पितामहमहेश्वरौ प्रणम्येते। पितामहो ब्रह्मा महेश्वरो भगवान् शिवः, पितामहश्च महेश्वरश्चेति पितामहमहेश्वरौ तौ देवौ नाट्यदेवौ। ब्रह्मा नाट्यस्य देवो नाट्यवेदस्य कर्तृकत्वात्, शिवो नृत्यस्य देवः। अद्य शिवशक्त्योरभिन्नत्वात् शक्तिः पार्वती अपि गृह्यते, अथ च तया प्रवर्तितं लास्यम् अपि। अतः शिवो नृत्यनृत्योर्देवः। प्रकृतप्रसंगे एतौ देवौ अभीष्टौ, अतः प्रणम्येते। कथं प्रणम्येते? शिरसा, शिरो मूर्धानम् आनम्य, प्रणम्य प्रणतिं विधाय, प्रणमनं नमनं प्रसादनार्थम् आदरार्थम् आत्माहंकार परिहारार्थं च। एवं हि प्रणमनक्रियया पितामहमहेश्वरौ प्रसाद्य तेनैव ब्रह्मणा यन्नाट्यशास्त्रम् उदाहृतम् उपदिष्टं तन्नाट्यशास्त्रं प्रवक्ष्यामि, तस्य प्रवचनं करिष्यामि इति अर्थः। नाट्यस्य मुख्यो अर्थः रसः। तस्य रसस्य अभिव्यक्तये नाट्ये अभिनयस्य प्राधान्यं। मङ्गलाचरणे शिरसा इति पदेन आङ्गिको अभिनयः सूचितः। ततो देवौ पितामहमहेश्वरौ प्रणम्य इत्यनेन वाचिको अभिनयः सूचितः। यतो हि प्रणामस्य यो विधिः शास्त्रैरुपदिश्यते स तु प्रणम्यं जनं संबोध्य आत्मनिवेदनपूर्वकं। यथा भो गुरो भारद्वाजगोत्रोत्पन्नो अमुकपुत्रो अमुकशर्माहं भवन्तम् अभिवादये इति। मङ्गलाचरणे ब्रह्मणः शिवस्य चानेकनामसु पितामहमहेश्वरौ इति नामोल्लेखः साभिप्रायः। अत्र द्वयोर्वर्णक्रमे मह मह इत्युच्चारणं भवति, अतः छेकानुप्रासः प्रयुक्तः। वाचिकाभिनयः सालङ्कारः। सालङ्कारं वाक्यं देवानां परितोषहेतुः। परितुष्टा देवा लोकहितैषिणो भवन्ति। इत्थं निर्विघ्नं हि नाट्यशास्त्रस्य प्रवचनम् इति। अतः परं भरतमुनिं प्रति मुनीनां प्रश्नाः समुदाहृताः। पुरा कदाचित् अनध्यायदिवसे आत्रेयप्रमुखाः ऋषयः नाट्यकोविदं भरतमुनिं पर्युपास्य प्रपच्छुः। प्रश्नकरणे विधिम् उपदिशति भगवान् श्रीकृष्णः श्रीमद्भगवद्गीतायां। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः इति। अस्याभिप्रायः यः तत्त्वदर्शी ज्ञानी भवति स पृष्टे सति अवश्यमेव तत्त्वज्ञानम् उपदिशति। कथं? प्रणिपातेन तुष्टः सेवया च प्रीतः। एतद् अतिरिक्तम् इदमपि ज्ञेयं यत् प्रश्नकरणस्य क उचितः कालः। यदि स तत्त्वदर्शी ज्ञानी कार्यान्तरे व्यापृतः स्यात्, श्रान्तः स्यात्, चिन्तितः स्यात्, व्यग्रः स्यात् अथवा कैश्चिद् विघ्नैः उपहितः स्यात्, तदा प्रश्नो न प्रष्टव्यः। अनुकूलं समयं वीक्ष्य तास्ताः अवस्थाः परीक्ष्य तञ्च अभिवादनेन सपल्पया प्रसाद्य एव अवसरोचितः प्रश्नः करणीयः। न अध्यायो अनाध्यायः। यस्मिन् दिवसे अध्यायो अध्यापनं न भवति सो अनध्याय दिवसः। अध्यापनाय वर्जितास्तिथयः सन्ति, तासु वर्जितासु तिथिषु अध्यापनं निषिद्धम्। प्रश्नोत्तरम् अपि अध्यापनस्य प्रकार एव। अतो अत्रानध्यायत्व प्रश्नं कर्तुम् उत्तरञ्च प्रदातुं न युज्यते। किन्तु अनध्यायस्य अन्यान्यपि कारणानि भवन्ति। तेष्वेकं कारणम् अतिथीनां पूज्यानाम् आगमनम् अपि भवति। अत्र आत्रेयप्रमुखा आगमनप्रयुक्तो अनध्याय इति समाधानम् उपपन्नम्। अन्यथा तु शास्त्रविरोधः। ब्रह्मैव यस्य गुरुर्नाट्यवेदस्य उपदेष्टा स भरतमुनिर्नाम शिष्यो नाट्यशास्त्रस्य असाधारणो वेत्ता विद्वान् इत्यत्र कः सन्देहः। अतो अत्र स भरतमुनिर्नाट्यकोविदः इत्युक्तः। स नाट्यवेदस्य ज्ञाता प्रयुक्ता च। स नाट्यशास्त्रं निर्मितवान्, अतो नाट्यतत्त्वानि सम्यक् विजानाति। एवं हि तं प्रश्नं कर्तुं युज्यते। एकदा अनध्याये स भरतमुनिः स्वपुत्रैः स्वकीयैः शिष्यैः, शिष्या अपि पुत्रा भवन्ति, परिवारतः शिष्यैः सहित्यर्थः सुखम् आसीन् आसीत्। स व्रत नियमानां पालनकर्ता, सदाचारी, नित्यं क्रियमाणं जप्यं जपकर्म संपन्नं कृत्वा
शिष्याणां मध्ये स्थित आसीत्। तस्मिन्नेव समये आत्रेय प्रमुखा ऋषयः तत्राश्रमं गत्वा तथासीनं भरतमुनिं सादरम् अभिवाद्य नाट्यशास्त्रविषयसम्बद्धान् प्रश्नान् चक्रुः। आत्रेय प्रमुखा ऋषयः कीदृशा आसन्? महात्मानो जितेन्द्रियबुद्धयस्ते आसन्। महात्मानः सदाशया उदारविचारोपेताः निष्कलुषमानसाः भवन्ति। जितेन्द्रियबुद्धयः येषाम् इन्द्रियाणि वशे आसन्, बुद्धिरपि सदसद्विवेकिनी स्थिरा विषयवस्तुग्रहणे समर्था। येषाम् इन्द्रियाणि वशे मनोनियन्त्रणे भवन्ति, तेषां बुद्धिरपि सत्त्वगुणविशिष्टा भवति, ते सुधियो भवन्ति। अत आत्रेयप्रमुखास्ते ऋषयः सद्गुणोपेताः तपस्विनो वस्तुतो जिज्ञासवः आसन्। आत्रेयप्रमुखा इत्यस्याभिप्रायः ये ऋषयः तत्र तथाभूतं भरतमुनिं प्रति गताः, तेषां प्रमुखो नेत्रपदप्रतिष्ठितो महर्षिः आत्रेय आसीत्। स ऋषीणां मुख्यः प्रतिनिधिः, अतः ऋषीणां पक्षतः स एव प्रश्नान् प्रपच्छ। अद्भुतं विस्मयकरं विशालं नाट्यवेदम् आलक्ष्य ऋषीणां मनसि पञ्च प्रश्नाः समुदिताः। पृष्टाः प्रश्नाः एवम् आसन्। प्रथमः प्रश्नः, ब्रह्मन् हे मुने, अयं नाट्यवेदः कथमुत्पन्नः, कथं निर्मितः? द्वितीयः प्रश्नः, अयं नाट्यवेदः कस्य कृते निर्मितः? तृतीयः प्रश्नः, नाट्यवेदस्य कति अङ्गानि? चतुर्थः प्रश्नः, किं प्रमाणो नाट्यवेदः? पञ्चमः प्रश्नस्तु नाट्यवेदस्य प्रयोगः कीदृशः? आत्रेय प्रमुखैः ऋषिभिः एते पञ्च प्रश्नाः भरतमुनिसम्मुखम् उपस्थापिताः। प्रथमः प्रश्नो नाट्यवेदस्य उत्पत्तिविषयकः। अनेन प्रश्नेन प्रयोजनम् अपि संलक्षितम्। द्वितीयः प्रश्नः स्पष्टतो नाट्यवेदस्य अधिकारिविषये पृष्टः। तृतीयः प्रश्नो नाट्यवेदस्य स्वरूपम् अधिकृत्य पृष्टः। चतुर्थप्रश्ने प्रयुक्तं प्रमाण इति पदं श्लिष्टं। प्रमाणम् आयतनम् आकारो वा? आकारविषयकः कलेवरविषयकोऽयं प्रश्नः। नाट्यवेदे कति श्लोकाः, के च विभागाः, कुत्र कुत्र किं किं च वस्तु, तेषां वस्तूनां किं प्रमाणं, प्रत्यक्षम् अनुमानं शाब्दं वा? यतो हि अप्रामाणिकं वस्तु प्रति न कश्चित् श्रद्धति। नाट्यवेदस्य दृश्यश्रव्यत्वात् प्रत्यक्षम् एवात्र प्रमाणं। नाट्यं हि चाक्षुषं क्रतुः, वेदस्तु क्रतुविषयः। एवं नाट्यवेदस्य श्रोत्रं चक्षुश्चेति द्वे प्रमाणे। पञ्चमः प्रश्नः प्रयोगविषयकः। अत्र प्रयोगविधिः पृष्टः। प्रयोगस्तु वाचिकाङ्गिकाद्यभिनयः। इत्थं प्रश्नानां लक्ष्यभूतः स नाट्यवेदो वेदसम्मितोऽस्ति। वेदेभ्यः प्रादुर्भूतो अत एव वेदतुल्यः। आत्मैव जायते पुत्रः इति न्यायाद् अयं नाट्यवेदोऽपि वेदरूप एव तेभ्यो जायमानत्वात्, अतो अस्य वेदरूपता। अपि च पंचमो वेदो नाट्यवेदः। आत्रेयप्रमुखास्ते ऋषयो महात्मान इत्युक्ताः। लोककल्याणानुरक्ता महात्मानः। लोकहिताय एव ते तथा विधान प्रश्नान् पृष्टवन्तो न त्वात्मनो ज्ञानार्थं हितार्थं वा। ते सिद्धाः स्वतपः प्रभावात् एतादृशान् विषयान् स्वयं विज्ञातुम् अर्हन्ति, किन्तु लोकहिताय तेषां प्रश्नानाम् उत्तराणि नाट्यकोविदस्य व्रतिनो भरतमुनेर्मुखादेव श्रोतुं श्रेयसे इति ते आप्तकामा ऋषयो अस्मिन् विषये कृतोद्यमा बभूवुः। मुनीनां प्रश्नान् श्रुत्वा भरतमुनिः उत्तरयति, कथं नाट्यवेदोत्पत्तिः इति। तेषाम् आत्रेयप्रमुखानां मुनीनां तद्वचनं नाट्यवेदं नाट्यशास्त्रं प्रति तान् प्रश्नान् श्रुत्वा ब्रह्मणः शिष्यो नाट्यकोविदो भरतो मुनिः उत्तरं दातुं समुद्यतः। क्रमशः एकैकं प्रश्नम् उत्तरितुं समुद्यतो बभूव। नाट्यवेदस्य वृत्तान्तम् आख्यातुं सारगर्भितवचोभिः वाक्यम् इत्यत्र जातौ एकवचनम् इति नियमाद् एकवचनं। तान् आत्रेयप्रमुखान् मुनिवर्यान् प्रति समुचितम् उत्तरं दातुम् आरब्धवान्। मुनीनां मुनिर्भरतः इत्येवम् अपि अन्वयं कर्तुं शक्यते, यतश्च निर्धारणम् इति नियमात्। अत्र मुनीनां भरतः सर्वश्रेष्ठो मुनि नाट्यशास्त्रकर्तिकत्वात् इत्यपि अर्थः प्रतीयते।
नाट्यशास्त्रे निबद्धाः श्लोकाः त्वेवं सन्ति। तेषां तद्वचनं श्रुत्वा मुनीनां भरतो मुनिः प्रत्युवाच ततो वाक्यं नाट्यवेद कथां प्रति भवद्भिः शुचिभिर्भूत्वा तथा वहितमानसै श्रूयतां नाट्यवेदस्य संभवो ब्रह्मनिर्मितः। पूर्वं कृतयुगे विप्रा वृत्ते स्वायंभुवेन्तरे त्रेतायुगेऽथ सम्प्राप्ते मनोर्वैवस्वतस्य तु ग्राम्यधर्मे प्रवृत्ते तु कामलोभवशङ्गते ईर्ष्या क्रोधादिसम्मूढे लोके सुखित दुःखिते देवदानव गन्धर्व यक्षरक्षो महोरगैः जम्बूद्वीपे समाक्रान्ते लोकपालप्रतिष्ठिते महेन्द्रप्रमुखैर्देवैः रुक्तः किल पितामहः क्रीडनीयकमिच्छामो दृश्यं श्रव्यं च यद्भवेत् न वेदव्यवहारोऽयं संश्राव्यः शूद्रजातिषु तस्मात्सृज अपरं वेदं पंचमं सार्ववार्णिकम् इत्येवं प्रकारैः स मुनीनां प्रश्नानाम् उत्तरं ददौ। भरतमुनिस्तान् ऋषीन् सम्बोध्य वक्तुम् आरब्धवान्। श्रूयतां नाट्यवेदसम्बद्धानि मे वचांसि। यथा ब्रह्मनिर्मितस्य नाट्यवेद्यस्य सम्भवः समुत्पत्तिरभूत् तथा सर्वं प्रवक्ष्यामि, किन्तु श्रवणात् पूर्वं भवन्तो अवहितमानसा भवेयुः। कथाश्रवणे तु मानसं स्वयमेवावहितं भवति तस्याः रोचकत्वात्। आबालवृद्धा दत्तावधानाः मनोयोगपूर्वकं कथां शृण्वन्ति, यतो हि कथायां सरसं वस्तु पदे पदे जिज्ञासां जनयति। तत्र मानसम् अवहितं कर्तुं यत्नो न विधेयः, तत् स्वयमेव भवति, किन्तु अत्र यत् श्रोतव्यं तस्मिन् गूढं शास्त्रीयतत्त्वम् अपि विद्यते। अतएव सप्रयत्नं सावधानमानसा भवितव्याः। ततोपि प्राक् शुचियो भवन्तु, यतो हि शुचिर्भूत्वा एव वेदाध्ययनं वेदश्रवणं च कर्तव्यम्। एषः सर्वथानुष्ठेयो धर्मः। अशौचावस्थायां वेदविषयकं किमपि कर्म निषिद्धम्। यस्योच्छ्वसिता वेदाः इति वेदाः परमेश्वर एव परम पवित्राः। अयं नाट्यवेदोऽपि तेभ्यो वेदेभ्य एव समुत्पन्नाः, अतएव अयमपि पवित्रः। अतो वेदवत् नाट्यवेदोऽपि परम पवित्रो भूत्वा श्रोतव्यः। शुचिता अपि न केवलं कायेन अपितु मनसा वचसा कर्मणा च। अतो सर्वात्मभिः भवद्भिः शुचिभिः भूत्वा इति साधूक्तम्। पितामहेन ब्रह्मा चतुरो वेदान् निर्मथ्य नाट्यवेद आविष्कृत इति नाट्यवेदो ब्रह्मनिर्मिति इत्युक्तवान् भरतमुनिः। पुराकाले स्वयंभुवे मन्वन्तरे यदा कृतयुगं समाप्तिं गतम् अथ च वैवस्वते मन्वन्तरे त्रेतायुगं समारब्ध तदा लोकस्य स्थितिः शोचनीया संवृत्ता। जनाः कामस्य लोभस्य च वशीभूता अधम कर्मसु प्रवृत्ताः। ये कामलोभाविष्टाः भवन्ति तेषां विवेकबुद्धिर्नश्यते। ते हीनवृत्तयः स्वार्थमेव पश्यन्ति। कामातुराः लोभोपहतचेतसः साहसिका भवन्ति। किमुचितं किं वा अनुचितम् इति अपरीक्ष्य एव कर्म कुर्वन्ति। अतो ग्राम्यधर्मे प्रवृत्ताः भवन्ति। ग्राम्ये ग्रामसम्बन्धिनि धर्मे स्वानुकूले स्वयं कल्पिते कर्मणि प्रवृत्ताः। यो धर्मः शास्त्रेण नानुमोदितः स ग्राम्यधर्मः। ग्राम्यधर्मप्रवृत्तिकारणात् लोके जना ईर्ष्या क्रोधादिभिः विवेकभ्रष्टा मतिभ्रान्ताः, अतएव सुखदुःखानुभवकारिणो भूताः। यद्यपि कस्यचित् एकान्ततः सुखं दुःखं वा नोपनतं, तथापि ये सदाचारिणः तेषां सुखम् अधिकं दुःखं तु स्वल्पं, किन्तु ये दुराचारिणः तेषां दुःखम् अधिकं सुखं तु स्वल्पमिति लोकप्रमाणम्। लोकपालैः प्रतिष्ठिते जम्बूद्वीपे यदा देवदानव गन्धर्व यक्षरक्षोर्महोर्गैः समाक्रान्तः परिव्याप्तो अभूत्, अत्र मानवजातीनाम् अनुल्लेखात् तासाम् अभावो न मन्तव्यः। देवदानव मध्यगतो हि मानवः, अतो देवादीनां कथनेन मानवजातेरपि ग्रहणम्। तदा महेन्द्रादिप्रमुखाः देवाः पितामहं ब्रह्माणम् उपसृत्य तम् अवोचम् यद् वयं क्रीडनीयकम् इच्छामो। क्रीडनीयकं क्रीडा सा क्रीडा तादृशी स्यात् यस्यां दृश्यं श्रव्यं च भवेत्, अर्थात् तस्यां क्रीडायां दर्शनीयं श्रवणीयं च वस्तु भवेदिति। एतादृशी क्रीडा अतः पूर्वं नासीत् कृतयुगे। अतः पितामहो देवैः प्रार्थितः तादृशीं विलक्षणां दृश्यश्रव्यसंयुतां क्रीडां तेभ्यः प्रदातुम्। अपूर्वा खल्वियं प्रार्थना, यतो हि सर्वसुखप्रदा वेदः सर्वश्राव्यो नास्ति। व्यवहारे शूद्रा वेदवर्जिताः, अतः सर्वेषां वर्णानां
उपयोगिनं कञ्चिद् अपरं पंचमं वेदं रचयतु इति पितामहो देवैः प्रार्थितः। कृतयुगे सर्वे जनाः सुखिनो भवन्ति, न क्वचित् दुःखलेशः, यतो हि कृतयुगः सत्त्वगुणप्रधानः, तस्मिन् युगे सत्यधर्मप्रवृत्तिः। अतः स्वे स्वे धर्मपालने अभिरतानां जनानां कृते अन्यस्य क्रीडनकस्य आवश्यकतैव नैव भवति। त्रेतायुगे सत्त्वे रजसो मिश्रत्वात् जनाः दुःखिताः भवन्ति। अतो दुःखानाम् अपनोदनाय कस्यचित् अन्यस्य क्रीडनकस्य आवश्यकता अनुभूयते। अतोऽत्र पितामहो नाट्यवेदम् आविष्कर्तुं प्रार्थितः। इदं नाट्यवेदं देवादिभिः सह सशूद्रा मानवा अपि द्रष्टुं श्रोतुं चार्हन्ति। देवैः प्रार्थितः पितामहः एवं कर्तुं स्वीकृत्य देवराजं महेन्द्रं विससर्ज। तत्त्वानि वेत्तीति तत्त्ववित्। ब्रह्मा स रहस्यं लोकं वेदं च विजानाति इति तत्त्ववित् कथितः। स तत्त्ववेत्ता ब्रह्मा योगं समाधिम् आस्थाय एकान्ते समाधौ स्थित्वा स्थिरचित्तो भूत्वा इत्यर्थः। ऋग् यजुः सामाथर्वान् सस्मार स्मृतिपथम् आनीतवान्। स्मरणं नाम दृष्टानुभूत विषयाणाम् अनुचिन्तनं मनसा दर्शनं वा। इत्थं सुस्थिरचित्तः सन् पितामहश्चतुरो वेदान् मनसा ददर्श। योगमास्थाय इत्यत्र योगस्तु चित्तवृत्तिनिरोध एव स एव समाधिः। समाधिदशायां वेदा ब्रह्मणो मानसे उपस्थिता। ततः स संकल्पितवान् यदहं नाट्यसंज्ञकं पंचमं वेदं ज्ञानसंहितां करोमि सद्यैव करिष्यामि इत्यर्थः। कीदृशं नाट्यवेदं सेतिहासम् इतिहाससहितम्। अधुना य इतिहासः प्रथितः स नात्राभिप्रेतः। भारतीयपरम्परायां तु यः पुरुषार्थचतुष्टय उपदेशपूर्वकं पुरावृत्तम् आख्याति स इतिहासः। धर्मार्थकाम मोक्षाणाम् उपदेशसमन्वितम् इति वृत्तकथायुक्तम् इतिहासं प्रचक्षते। यथा रामायणं महाभारतं वेदार्थानाम् उपबृंहणम् इतिहासयोगेन क्रियते। पुनः कीदृशं नाट्यवेदं धर्म्यम् अर्थ्यं धर्मार्थसाधनं यशस्यं यशः प्रापकं। नाट्यवेदात् धर्मादिपुरुषार्थचतुष्टयस्य सिद्धिर्भवति। तदर्थ्यं च तस्माद् अभिलषितपदार्थानां प्राप्तिर्भवति। यशस्यं च भिन्नरुचीनां जनानां बहुधाप्येकं समाराधनम् इति मनोरमत्वात् सर्वदिक्षु व्याप्तं भवति। सोपदेशम् उपदेशजननम्। उपदेशोऽपि कान्तासंमितः सरसः सर्वजनग्राह्यो हृद्यः। ससंग्रहं लोकोपकारकविषयाणां संग्रहेण सहितं। तथा चागामिनि काले लोकहितपराणां सत्पराणाम् अनुदर्शकं मार्गनिर्देशकम्। पुनश्च कीदृशं सर्वशास्त्रार्थसम्पन्नं। सर्वाणि शास्त्राणि सर्वशास्त्राणि तेषां सर्वशास्त्राणाम् अर्थाः सर्वशास्त्रार्थाः। तैः अर्थैः सम्पन्नं परिपूर्णं यस्मिन् सर्वाणि शास्त्राणि स्वकीयैः अर्थैः सह सन्निविष्टानि तादृशं नाट्यवेदं निर्मितवान्। पुनरपि कीदृशं सर्वशिल्पप्रवर्तकं सर्वेषां शिल्पानां प्रवर्तकं। शिल्पमिति पदेन कलानाम् अपि ग्रहणं कर्तव्यम्। इत्थं नाट्यवेदे सर्वासां विद्यानां सर्वेषां शास्त्राणाम् इतिहासादीनां च सन्निवेशं प्रदर्शितम्। चत्वारि नाट्याङ्गानि स्मृतानि यानि विना नाट्यस्य कल्पनैव न भवितुं शक्यते। तानि सन्ति पाठ्यं गीतम् अभिनयो रसश्च। कस्माद् वेदात् किं नाट्याङ्गं गृहीतम् इति सूचयति एवं। ब्रह्मा ऋग्वेदात् पाठ्यं संवादं, सामवेदात् गीतं, यजुर्वेदात् अभिनयम्, अथर्ववेदात् रसान् गृहीतवान्। नाट्यं संवादरूपं भवति। नाट्यस्य यदपि कथावस्तु तद् अभिनेत्री मुखेन प्रयुक्तैः पाठ्यैः संवादैरेव प्रस्तूयते। पात्राणि तत्र परस्परं संवदन्ते। संवादानां प्रभावशालिनी प्रस्तुतिरेव नाट्यस्य साफल्यहेतुः। अतः पाठ्यस्य विशिष्टं महत्त्वं व्यक्तं सुस्पष्टम् उच्चारणम् एव पाठ्यम्। अत्र स्वराणाम् अलङ्काराणां योजनया सुसज्जितम् उच्चारणं काम्यं। सुविहितं पाठ्यं समुचितसम्प्रेषणीयतां घटयति, अभिनयञ्च विशदयति। ऋग्वेदे स्तुतयः संवादतत्त्वानि चोपलभ्यन्ते, तेभ्य एव पाठ्यं गृहीतम्। गीतं नाट्ये पाठ्यस्योपरञ्जकम्, अभिनयस्य च जीवितम्।
रसचर्वणापि गीतस्यानुयोगतः सिद्ध्यति। गीते वाद्यस्यापि समाहारः। यज्ञार्थं यजुर्वेदः। यज्ञकर्मणि प्रवृत्तानां विविधा आङ्गिक्रियाः चेष्टा वा भवन्ति। तेषां परिधानोष्णीषादि विषयेऽपि नियमाः भवन्ति। अतो यजुर्वेदाद् अभिनयान् जग्राह। एवमेव विभावादिजीवितो रसोऽपि अथर्ववेदाद् गृहीतः। इत्थं चतुर्भ्यो वेदेभ्यः समुद्धृत्य उद्धृत्य क्रमशः सर्वाण्यपि नाट्याङ्गानि पाठ्यं गीतम् अभिनयन् रसांश्च आदाय नाट्यवेदं निर्मितवान् पितामहो ब्रह्मा। अतः परं नाट्यप्रयोगाय ब्रह्मणा इन्द्रः आदिष्टः। इत्थम् उपर्युक्त विधिना नाट्यवेदः प्रकल्पितः। भगवान् ब्रह्मा वेदज्ञः। स वेद सम्बद्धान् उपवेदान् अपि विजानाति। वेदज्ञो भगवान् ब्रह्मा महेन्द्रादिभिः प्रार्थितो नोदितश्च। वेदोपवेद संबद्धं नाट्यवेदं रचयामास। चतुर्णां वेदानाम् उपवेदा अपि चत्वारः। ऋग्वेदस्य आयुर्वेदः, यजुर्वेदस्य धनुर्वेदः, सामवेदस्य गन्धर्ववेदो, अथर्ववेदस्य च स्थापत्यवेद इति। ब्रह्मा त्विमान् सर्वान् वेत्ति, अतएव स सर्वविद् इति प्रोक्तः। सृष्टिरचना निपुणस्य तस्य सर्ववेदित्वात् नाट्यवेदरचनायां सामर्थ्यं स्पष्टमेव। अथ नाट्यवेदम् उत्पाद्य विनिर्माय ब्रह्मा सुरेश्वरं देवाधिराजं महेन्द्रं संबोध्य तस्य प्रयोगाय अभिनयाय रंगशालायां प्रदर्शनाय वा आदिदेश। स कथितवान् यदयं नाट्यवेद इतिहासरूपो मया सृष्टः समुत्पादितो विनिर्मितो वा। अतः परमस्य प्रयोगो अभीष्टः। यथा यजुर्वेदे वर्णितान् यज्ञान् तैस्तैर्विधिभिः यजमानाः सम्पादयन्ति तथैवायं नाट्यवेदोऽपि प्रयोगार्हो अभिनेयः। सोऽयं सुरेषु देवेषु नियुज्यतां प्रयुज्यताम्। इतः पूर्वम् अस्याध्यायस्य 15 श्लोके कथितं नाट्याख्यं पंचमं वेदं सेतिहासं करोम्यहम्। अत्र कथितम् इतिहासो मया श्रेष्ठः इति। द्वयोरपि वचनयोर्न कोऽपि भेदः। प्रथमवचनस्यैव संक्षिप्तानुवादो द्वितीयं वचनम्। इतिहासलक्षणं तु पूर्वं प्रदत्तम् अस्मिन्नेव क्रमे। इन्द्रो अस्य नाट्यवेदस्य अभिनयं देवैः कारयतु। अपि सर्वे देवा नाट्यप्रयोगं कर्तुम् अर्हन्तीति शङ्कायां के तत्रोपयुक्ताः स्युरिति निर्दिशति पितामहः। एवं हि नायकगुणाः आख्यायन्ते। यः कुशलो वस्तुग्रहणे तद्धारणे च सुयोग्यः, विदग्ध ऊहापोहकरणे समर्थः, समाजे सभायां वा वाग्व्यवहारे दक्षो वाक्पटुः, यश्च जितश्रमो नाभिनयपरिश्रान्तः स नाट्यप्रयुक्ता अभिनेता नटभूमिको वा भवितुम् अर्हति। एभिः गुणैः सम्पन्ना देवा येऽपि स्युः ते अत्र नाट्यप्रयोगे प्रयोक्तव्याः नेतरे। अनेन अभिनेत्रीणां चत्वारो गुणाः प्रोक्ताः। नाट्यप्रयोगे देवानाम् असामर्थ्यं ऋषीणां च सामर्थ्यम् अत्र नाट्यशास्त्रे प्रतिपादितम्। नाट्यवेदं निर्माय ब्रह्मणा सुरेश्वरं प्रति यदुक्तं तन्निशम्य शक्रो विनतेन शिरसा बद्धाञ्जलिर्भूत्वा भगवन्तं पितामहं प्रणम्य निवेदितवान् यदेते देवा नाट्यप्रयोगे रंगकर्मणि अयोग्या असमर्थाः सन्ति। नाट्यतत्त्वानां ग्रहणे धारणे ज्ञाने प्रयोगे चैते नितान्तम् अशक्ताः सन्ति। एभिर्नाट्यप्रयोगो दुष्कर इत्यहं वेद्मि। ये प्रमुखा देवास्ते तु स्वाधिकारे अप्रमत्ता तन्निर्वाहे निरन्तरं निरता। अतस्तेषां समयाभावः। अन्ये श्रमभीरवो नाट्यं प्रति रुचिं न प्रदर्शयन्ति। बलान् नियोजिताश्चेत प्रयोग एव न साधु स्यात्। अतो देवानां नाट्यप्रयोगे असामर्थ्यं भवत्कृते न किमप्यभिज्ञेयम्। य इमे ऋषयस्ते तपस्विनः सदाचारिणो व्रतिनः यमनियम पालने दृढसङ्कल्पा अतस्ते नाट्यप्रयोगं विधातुं शक्ताः समर्थाः। एते ऋषयो वेदानां रहस्यं जानन्ति। अतः समानविषयत्वात् नाट्यवेदस्य ग्रहणे धारणे प्रयोगे च सामर्थ्यवन्तः। एतेषां प्रयोगः शास्त्रसम्मतः प्रशंसनीयो यशस्यश्च भविष्यति। अतः परं ब्रह्मा नाट्यप्रयोगाय भर्तं निर्दिष्टवान्।
शक्रेण निवेदितम् असामर्थ्यं वचनं श्रुत्वा अम्बुजसम्भवः कमलयोनिः ब्रह्मा मां भरतमुनिं नाट्यवेदं प्रयोक्तुं निर्दिष्टवान्। हे अनघ, निष्पाप भरतमुनिं प्रति इदं संबोधनं साभिप्रायम्। शक्रः पापकर्मा पुराणान्यत्र प्रमाणम्। किन्तु शक्रप्रमुखैः देवैः ब्रह्मा नाट्यवेदसर्जनाय प्रार्थितः। अतः सृष्टे नाट्यवेदे तेषामेव प्रथमोऽधिकार इति नयनियमात् तस्य प्रयोगाय प्रथमं शक्र एव पितामहेन निर्दिष्टः। असमर्थस्य तस्यैव परामर्शात् ब्रह्मा भरतमुनिं निर्दिष्टवान्। पुनश्च यदि नाट्यवेदस्य श्रवणे शुचित्वम् अपेक्षते तदा तु तस्य प्रयोगे अनघत्वं निष्पापत्वं नितान्तम् अपेक्षितम्। अतः साभिप्रायं सार्थकं चेदं संबोधनम्। भरतमुनिः अन्ये चार्षयो निष्पापाः पुत्र शतसंयुतः त्वमस्य प्रयोक्ता भव इति भरतमुनिः पितामहेन आज्ञप्तः। एवम् आज्ञापितो भरतमुनिः प्रथमं तु ब्रह्मणैव नाट्यवेदः शिक्षितः। ब्रह्मा भरतं नाट्यवेदम् अध्यापयामास। ततः प्रशिक्षितो भरतमुनिः स्वपुत्रान् सरहस्यं नाट्यवेदम् अध्यापयामास। तस्य सुनिपुणं प्रयोगं चापि कारयामास। अत्र शिष्याः एव पुत्रा मन्तव्याः। अस्य पाठ्यांशस्य अन्ते भरतपुत्राणां संख्या तेषाञ्च नामानि उद्धृतानि। पुत्रशतसंयुक्तः इति पितामहवचनात् भरतपुत्राणां संख्या 100 इति ज्ञायते। अत्रैव प्रथमाध्याये तेषां नामानि कीर्तितानि। शाण्डिल्यः, वात्स्यः, कोहलः, दत्तिलः, जटिलः, अम्बष्टः, तण्डुः, अग्निशिखः, सैन्धवः, पुलोमा, शाद्बलिः, विपुलः, कपिञ्जलिः, बादरिः, यमः, धूम्रायणः, जम्बुध्वजः, काकजङ्कः, स्वकर्णकः, तामसः, कैदारिः, शालिकर्णः, दीर्घगात्रः, शालिकः, कौत्सः, ताण्डायनिः, पिङ्गलः, चित्रकः, बन्धुलः, भल्लकः, मुष्टिकः, सैन्धवायनः, तैत्तिलः, भार्गवः, शुचिः, बहुलः, अबुधः, बुधसेनः, पाण्डुकर्णः, केरलः, ऋजुकः, मण्डकः, शम्बरः, वञ्जुलः, मागधः, सरलः, कर्ता, उग्रः, तुषारः, पार्षदः, गौतमः, बादरायणः, विशालः, शबलः, सुनाभः, मेषः, कालियः, भ्रमरः, पीठमुखः, मुनिः, नखकुट्टः, अश्मकुट्टः, षट्पदः, उत्तमः, पादुकः, उपानः, श्रुतिः, चाषस्वरः, अग्निकुण्डः, आज्यकुण्डः, वितण्ड्यः, ताण्ड्यः, कर्तराक्षः, हिरण्याक्षः, कुशलः, दुस्सहः, लाजः, भयानकः, बीभत्सः, विचक्षणः, पुण्ड्राक्षः, पुण्ड्रनासः, असितः, सितः, विद्युज्जिह्वः, महाजिह्वः, शालङ्कायनः, श्यामायनः, माठरः, लोहितांगः, संवर्तकः, पंचशिखः, त्रिशिखः, शिखः, शंखवर्णमुखः, षण्डः, शंकुकर्णः, शक्रनेमिः, गभस्तिः, अंशुमालिः, शठः, विद्युतः, शातजङ्घः, रौद्रः, वीरश्च। एतानि सन्ति नामानि भरतपुत्राणाम्। अत्र 100 इति उक्त्वा 5,100 नामानि प्रोक्तानि। चिन्त्यम् एतत् एते यथा योग्यं भूमिकासु नियोजिताः भरतपुत्राः। प्रियाः छात्राः, अस्मिन् पाठ्यांशे सर्वप्रथमं नाट्यशास्त्रस्य यन्मङ्गलाचरणं तस्य विवेचनं कृतं। त्रिधा भवति मङ्गलाचरणम्: आशीर्वादात्मकं, नमस्कारात्मकं, वस्तुनिर्देशात्मकं वा। अत्र मया प्रतिपादितं यत् अस्मिन् भरतमुनिकृते मङ्गलाचरणे मङ्गलाचरणस्य त्रैविध्यं सम्पन्नं भवति। अतः परं नाट्यशास्त्रम् अधिकृत्य मुनीनां जिज्ञासा भरतमुनिं प्रति प्रकटिता बभूव। आत्रेयप्रमुखाः ऋषयः
भरतमुनिं पञ्चप्रश्नान् पृष्टवन्तः। तस्य प्रश्नसमूहस्य उत्तरं ददौ भरतमुनिः। स कथितवान् यत् इन्द्रप्रमुखैः देवैः प्रार्थितः पितामहः सर्वप्रथमं क्रीडनीयकरूपेण नाट्यवेदस्य रचनां कृतवान्। नाट्यवेदं कृत्वा पितामहः इन्द्रम् आदिष्टवान् तस्य प्रयोगाय, किन्तु इन्द्रः देवानां प्रवृत्तिम् आलोच्य ब्रह्मणः आदेशं प्रति सविनयम् अस्वीकृतिं ददौ। तत्पश्चात् ब्रह्मा भरतमुनिम् आदिष्टवान् यत् स्वपुत्रैः सह अस्य नाट्यवेदस्य प्रयोगं कुरु। एवम् आज्ञाप्य ब्रह्मा भरतमुनिं प्रथमं नाट्यवेदं शिक्षितवान्। ततः भरतमुनिः तं नाट्यवेदं संक्षिप्य नाट्यशास्त्रं निर्मितवान्। तस्य नाट्यशास्त्रस्य प्रयोगः स्वपुत्रैः सह कृतवान् इति अस्य पाठस्य विषयसङ्ग्रहः। प्रियाः छात्राः, अद्य भवन्तः मनोयोगतः अस्य पाठस्य श्रवणं कृतवन्तः। एतदर्थम् अहं भवान् प्रति साधुवादान् विज्ञापयामि।